कृष्णन महाभाग किंचित लक्ष्मी तंत्रम अपि अध्येष्यामः। यद्यपि अस्य पाठ्यक्रमे यावत् सम्मिलितं तावत् अधीतम् अस्माभिः 10 अध्यायपर्यन्तम्। अस्य अग्रे किंचित विशाखयूप चतुर्व्यूहानां श्रीसूक्तेन यत्र समन्वयः भवति तम अध्येष्यामः। अन्विष्यतां को वर्तते। ओम नारायणः परो व्यक्ता दण्डमव्यक्त संभवं मंडस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। मंडस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। लक्ष्मी तंत्रम्। लक्ष्मी तंत्रम अत्र न मिलते, डिलीट इति नाम दिया जाता। तावत् शिवार्गमणि दीपिका पर्यालोच्यते। भवतां ग्रन्थः आगतः लक्ष्मीतन्त्रं। लक्ष्मीतन्त्रम् आगतः स्वामीजी। तस्मात् किञ्चित् पठ्यतां। 13 अध्यायः 13 अध्यायपर्यन्तं ततः अग्रे पठ्यताम्। 14 अध्याय सिसृक्षा लक्षण श्रीः ज्ञानस्वरूपो भगवान् देशकालाद्यभेदितः वासुदेव परं ब्रह्म गुणशून्यं निरञ्जनम् सुखं सदैकरूपं तु षाड्गुण्यमजरामरम् तस्याहं परमा शक्तिः अहंता शाश्वती ध्रुवा व्यापार शक्तिरेषा मे सिसृक्षा लक्षणा भवेत् अयुत कोट्योग कोटिकोट्ययुतां शतः साहं सजामि स्वाच्छन्द्याते भेदमुपेयुषि चेत्यचेतन भावेन तिश्चेतनोनयोः चेत्यचेतनतां प्राप्त संविदेव मदात्मिका संविदेव हि मे रूपं स्वच्छ स्वच्छन्द निर्भरा सात्विक्त्वरसवद्योगात् स्त्यानतां प्रतिपद्यते अतो निरूप्यमानं तत् चैत्यं चित्वा मुपेष्यति यथा हिवह्निनालीढम् इंधनं तन्मयं भवेत् एवं चिता समालीढं चैत्यं चिन्मयतां व्रजेत् नीले पीते सुखे दुःखे चित्स्वरूपमखण्डितं विशिनष्टि विकल्पस्तच्चित्र योपाधि संपदा। 14 विकल्प स्वरूप विकल्पोऽपि हि मद्रूपं स्वाच्छन्द्यादेव निर्मितं चैत्यं विकल्प्यते
येन बर्हिरन्तर्व्यवस्थया न बहिर्नैव चान्तश्चित् विकल्पः अपि ममैव रूपम् इति अत्र विकल्प इति पदेन यतोहि यत्र प्रत्यभिज्ञा सूत्राणि अपि उदाहृतानि सन्ति अतः पातञ्जलानां शब्दज्ञानानुपाति वस्तुशून्यो विकल्पः अत्र मन्ये नाभिप्रेतुम् तत्र वस्तुशून्यो विकल्पः इति विकल्पः तादृशः विकल्पः श्रियः महालक्ष्मीर्रूपं भवितुं न शक्नोति अत्र आश्यानता विमर्श एव तान्त्रिकाणां मते विमर्श एव विद्यासंयोगेन आश्यानतां प्राप्तः विकल्प इति नामधेयः भवति तत्र आश्यानता प्राप्तः अपि विमर्शः विमर्श एव भवति तर्हि एव भगवती ब्रवीति विकल्पः अपि मे रूपम् अग्रे स्वाच्छन्द्यादेव निर्मितं चैत्यं विकल्प्यते येन बहिरन्तर्व्यवस्थितं न बहिर्नैव चान्तस्तच्चिद्रूपं मम यत् तत्परं वेद्यवेदकरूपेण भेद्यते मे स्वयं तया यद्विकल्पैरनाक्रान्तं यच्छब्दैरकदर्थितं यदुपाधिभिः अम्लानं गोपं तच्चेत्यदाङ्गतम् दूरापास्तविकल्पेन चेतसा यत्र भूयते मध्यमामृत्तिमास्थाय चैत्यं संवित्तया तदा यथा चक्षुस्थितं रूपं बाह्ये स्वं रूपमीक्षते तथा ज्ञानस्थितं रूपं केजे स्वं रूपमीक्षते यथा वह्निसमाविष्टं काष्ठं तद्रूपमीक्षते तथा संवित् समाविष्टं चैत्यं संवित्तयेक्षते वेद्यं वेदनतां नीत्वा यदा वेत्रा निरूप्यते तदा वित्तमयी साहं प्रत्यक्षा स्फुटभासिनी शुद्धचिन्मयी अहं दैव हि चित्तत्वं वेद्याद्भिन्नं स्वलक्षणं सा चाहमेव तेनाहं सर्वतः शुद्धचिन्मयी सर्वतः शुद्धचिन्मयी शुद्धचिन्मयी संप्लुते पदद्वीपे प्राप्ते कथ्येचिदं बुधो मज्जदाञ्चैव चैत्यानाम् अस्मि हस्तावलम्बनं मध्यानामृतनिश्यत्तक्षालिता शेषवासनाः मामेवात्परिपश्यन्ति चैत्यौघग्रसिनीर्जितम् मम चित्तैकरूपाय वेद्यवेदकताञ्जनाः अविद्ययैव मन्यन्ते मत्सङ्कल्पितया पुरा न शान्ता नोदिता नापि मध्यमाहं सरोपदः मद्विवेकजुषामेवं प्रकाशे जागरास्वपि परित्यक्तविभागेन निस्तरङ्गेन चेतसा ज्ञाये विकल्प्यमानातु प्रत्यक्षाप्यस्मि विस्मृता पुरस्थितो यथा भावश्चेतसोऽन्याभिलाषिणः न भासते तथैवाहं न भासे वासनाजुषां बुभुत्सावान् यथा वृत्तिर्निरुध्यान्यत्र चेतसा प्रत्यक्षमेक्षते वस्तु तथा मां शुद्धसंविदं सदैव प्रतिबद्धाय भान्त्या एव वपुर्मम प्रत्यक्षं चेत्यसञ्चारकाले विमलात्मनां यथा जात्यासितं वस्त्रं रक्तं रागेण केनचित् पुनः स्ववर्णमप्राप्य नैव रागान्तरं शयेत् नीलाद्येवं विदन् पीतं मध्ये शुद्धचिदात्मनि मयि चेन्नैव विश्रान्तपीतं विद्यात् कथं वयं तथैवोच्चारयन् वाक्यं वर्णात् वर्णं कथं व्रजेत् यदि मध्येन विश्रान्तो मयि शुद्धचिदात्मनि एवं शुद्धा स्वतन्त्रापि यदाकारोपरागिणी दत्यागापरसञ्चारा मध्ये शुद्धैव आम्यहम् सान्विन्मय रूपं स्वरूप दक्षिणेतर संचार निरोधान् मध्यमाश्रितः अग्निशोमेन्धनो भाव प्रकाशेति मे पदं धिया ध्येयमनालभ्य विषयं चास्पृशन् बहिः यदन्तरा वेदयते तन्मे रूपमनाकुलम् अनुवृत्ता तु या सम्यक् तेजस्य पितमस्यपि आदिभावेऽप्य भावेऽपि सा मे तनुप्रकर्पुरा निवृत्तविषयेच्छस्य
मद्भक्त्यल्लसितात्मनः उल्लसितात्मनः निवृत्त आन्तरं विषयेच्छस्य निवृत्त विषयेच्छस्य निवृत्तविषयेच्छस्य मद्भक्ति उल्लसितात्मनः आन्तरं यदनालम्बम् अहन्तं तद्वपुर्मम तदेवाभ्यस्यमानानां देहप्राणाद्यगोचरं विवेकिनामहं रूपं मद्भावेनावतिष्ठते ततस्तेजो तथैवार्कं यज्यते न तु जन्यते भावैश्चित् रूपमप्येवं व्यक्तं चैव न जन्यते भावेर्विना यथा भानुः समुदेति नभस्थले वेद्येर्विनैव मे रूपमेवं प्रद्योतते स्वयम् अत्यन्ताच्छ स्वभावत्वाद् स्फटिकादिर्यथा मणिः उपरक्तो च पाद्यैस्तु स्वेन रूपेण नेक्ष्यते संसर्गाध्यासेन यथा स्फटिकमणिः तत्र जपाक् पुष्पादि संसर्गेण रक्तं प्रतीयते तद्वदेव स्वेन रूपेण नेक्ष्यते मत्सङ्कल्पसमुद्रिक्तैः चेत्यैः स्वच्छाहमप्यथ पृथग्जनैर्न लक्ष्यास्मि नैवाहं नास्मि तावत् कुण्डलादेर्यथा भिन्ना न लक्ष्या कनकस्थितिः न च शक्या विनिर्देष्टुं तथाप्यस्त्येव सा ध्रुवम् एवं नित्या विशुद्धा च सुखदुःखाद्यभेदिता स्वसंवेदन संवेद्या मम संविन्मयी स्थितिः सर्वाकार स्वरूप विज्ञातरि तथा ज्ञाने ये ये जानाति नान्वयः योऽयं यदन्वयः सोऽयं प्रत्यायार्थविशेषितः देशकालक्रियाकाराः प्रसिद्धा भेदहेतवः तान् वेदति या संवित् तस्या भेदः कुतो भवेत् चेत्यभेदो हि यः कालो भूतादित्रितयात्मकः संविन्महो दधोऽसोऽपि विलीनस्तन्मयो भवेत् यदा हि वर्तमानायां मयि भूत भविष्यति प्रतिक्षिप्ते तदा चेयं नैव स्यात् वर्तमानता आधारोऽहमशेषाणां नैवाधेयास्मि केनचित् देशोऽप्याधरतः क्लुप्तस्ततो मे नैव विद्यते काप्यवस्था न मे सास्ति यस्यां संविन्न वर्तते तेन मां चित्तनामेकां सर्वाकारामुपासते सर्वात्मरूप कालो देशस्थताकारः क्रियाकर्ता च कर्म च करणं सम्प्रदानं च भवेद्यच्च ततः फलं भोगो भोक्ता च तत्सर्वं विलीनं संविदात्मनि देवादैत्यास्तथा नागा गन्धर्वारक्षसाङ्गणाः विद्याधरा पिशाचाश्च भूताश्चेति गणाष्टकं मनुजा बहुधात्मानो वर्णकर्मादिभेदितः पशवोऽधमृगाश्चैव पक्षिणश्च सरीसृपाः स्थावराश्च तथैवान्ये कपूयचरणात्मकाः कपूयचरणात्मकाः य इहाभ्यासा कपूयचरणा भवन्ति कपूयचरणा चाण्डालयोनिं योनिं वा कपूयचरणः कुत्सितम् आचरणं येषु कुत्सितमाचरणं निम्नश्रेणी के जीव स्वर्गस्था नरकस्थाश्च लोकाश्चैव तदुर्जश सरिद्वीपसमुद्राश्च विविधाह्यण्डपद्धतिः उच्चावचानि तत्त्वानि विविधाः शब्दराशयः भोग्यं भोगोपकरणं भोगस्थानं च यत्स्मृतम् कोशाः षट्कोशजाश्चैव चेतना चेतनात्मकाः शुद्धाशुद्धमयी भावो पुरुषार्थश्च दुर्विधः सर्वं प्रकृतिभिर्नद्धं कालेन कलितं तथा इत्येतत् सकलं वस्तु भावाभावस्वरूपकम् अमन्मयं मन्मयं च मयि लीनमवस्थितं सर्वात्मना सदैवाहं स्वच्छन्दचिन्मयी परमानन्दमय स्वरूप लक्ष्या सुखमयी शांता
भावे भावे विपश्चिता एवं व्यवस्थिता या मे तिरो भावाभिधानया बद्धा शक्त्या तु चिच्छक्तिः स्वतममान्नैव विन्दति यदा निर्विद्यते सासो मदनुग्रहबिन्दुना उपायैर्मां तदाराध्य देवश्चिच्छक्तिसंज्ञकः सङ्क्षिण्वन् निखिलान् क्लेशान् विधून्वन् वासनारजः संप्राप्य ज्ञान सद्भावं योगक्षपितबन्धनः मामेव परमानन्दमयीं लक्ष्मीं स विन्दति। मामेव परमानन्दमयीं लक्ष्मीं स विन्दति। योगेन क्षपित किल्बिषः। योगः अग्रे 40तमे अध्याये योगः किं भवति इति अग्रे वक्ष्यति। बहु आकरः ग्रन्थः वर्तते। किन्तु इति श्री पाञ्चरात्रसारे लक्ष्मीतन्त्रे लक्ष्मीस्वरूपप्रकाशो नाम 14ोऽध्यायः। पद्मने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। पद्मानने पद्मिनि पद्मवृ पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम्। ये श्रीसूक्तस्य लक्ष्मी सूक्तम् इति केषाञ्चित् मते श्रीसूक्तस्य अग्रिमः भागः लक्ष्मी सूक्तम् इति प्रतिपाद्यते। सरसिजनिलये इत्यादि श्लोक संग्रह सरसिजनिलये सरोजहस्ते धवलधरां सुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोगे त्रिभुवन भूति गरि प्रसीद मह्यम् वर्तते। विष्णुपत्नी क्षमां देहि माधवी माधवप्रियां विष्णोः प्रियसीं देवीं नमाम्यच्युतवल्लभाम्। तत्र बहुविधपाठभेदाः सन्ति। भवतां ग्रन्थे हिंदी व्याख्या अपि वर्तते। मम पार्श्वे पंचदशोऽध्याय। अच्छा। ओम नमो अहमर्थाय परिगृहीतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्राङ्कराग्रे दधतमरुगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। ओं नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ब्रह्मविद्यायाः तत्र आनन्तर्यं भवति। अष्टवर्षणम् किं ब्राह्मणम् उपनयीत अध्यापयीत। ब्राह्मणान् उपनयीत। अस्मिन् प्रयोगैकदर्शनात् उभयोः यः उपनयीत तेनैव अध्यापनीयम्। तत्र अनेन प्रत्याक्षेप्यते केनचित् वृत्त्यादि कर्षिताः यदि आचार्याः न मिलन्ति, वृत्तिकर्षितः आचार्यः अन्यत्र प्रस्थितः प्रव्रजितः वा तर्हि एवं अस्य का गतिः स्यात् प्रयोगैक्यस्य। तत्रापि प्रयोगैक्यं तत्र ऐक्यं तावत्तु भवति। आनन्तर्ये अतः इति कृष्णवेदार्थ साङ्गवेदार्थम् अधीत्य तदनन्तरं ब्रह्मविचारे प्रवृत्तिः स्यात्। धर्मब्रह्मणोऽपि वैदिकसिद्धत्वात् अनधीतवेदस्य तद्विचारः अनुपपत्तेः। ततः केवलाध्ययनानन्तरं ब्रह्मविचार इति चेत् भवतु नाम तादृशम् अध्ययनं तदनन्तरं तु धर्मविचारः तस्य ततसिद्धौ सिद्ध्याभावात्
तत्र धर्मविचारः भवति, अध्ययनानन्तरं तु धर्मविचारः भवति इति वादिनः आशङ्क्यते। अथा तु तद्धर्म ब्रह्म जिज्ञासा इति उभयोः समुच्चयः नास्ति। यथा श्रीभाष्ये श्रीवैष्णवादिषु तो आनन्तर्यम् अत्र संस्कारानन्तरम् एव युक्वासं वयं ह्यः अस्माभिः किम् अधीतं ब्रह्मविचारात् पूर्वं भावित्वं युक्तम् इति विचारस्य पूर्वभावित्वं वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं युक्तम् इति भाष्यं तथा विशिवार्कमणित्वे वेदाध्ययनस्य इति अस्मादिनि छन्दसि प्रभृति आरभ्य षडङ्गो वेदो ननु षडङ्गो वेदोऽध्येय इत्यादि स्मृतिषु व्याकरणादेः अध्ययनमात्रं विधीयते न तु तदर्थावगमपर्यन्तम् अध्ययनम् अर्थावगमे न भवति। अतो न दृष्टद्वारलाभ इति चेन्न प्रकृतिप्रत्ययविभागादिज्ञानफलकस्य व्याकरणादेः अङ्गत्वानि अनुपपत्त्यैव तदध्ययनास्यर्थज्ञानपर्यन्तत्वसिद्धेः अन्यथा तस्य अदृष्टार्थङ्गत्वप्रसङ्गात् एवं चाङ्गाध्ययनस्य अर्थज्ञानपर्यन्तत्वात् तन्न्यायेनापि वेदाध्ययनस्य अर्थज्ञानपर्यत्वसिद्धिरिति। एवं अर्थज्ञानफलगतया स्वाधिकारेण स्वविधिरेवाध्ययनस्य प्रयुक्तिर्नाध्यापनविधिनेति तस्य पूर्ववृत्तत्वोपदेत्याह ब्रह्मविचारात् पूर्वभावित्वं युक्तम् इति। कथम अध्यापनविधि प्रयुक्तत्वे ब्रह्मविचारात् पूर्वभावित्वं युक्तमिति। तदसिद्धौ सिद्ध्याभावात् तथा कथम अध्यापनविधि प्रयुक्त्वे तस्य पूर्ववृत्तत्व अनुपपत्तिरिति चेदुच्यते। अध्यापनविधि प्रयुक्त्वे न्यतो लब्ध अनुष्ठाने कस्मिन् पृष्ठे वर्तते? ಇದು 39 विश्वदा ब्रह्मविचारात् पूर्वभावित्वं युक्तम् इति। अध्यापनविधि प्रयुक्तत्वे तस्य पूर्ववृत्तत्वानुपपत्तिरिति चेत् अध्यापनविधि प्रयुक्तत्वे अन्यतो लब्धानुष्ठाने तस्मिन् अर्थज्ञानकामो अधिकारी न कल्पनीयः। तत्पुरा मीमांसितं तत्र आचार्यस्य माणवकस्य अध्येतुः अर्थज्ञानकामः न भवति। लब्धानुष्ठाने अध्यापनविधि प्रयुक्तत्वे अन्यतो लब्धानुष्ठाने तस्मिन् अर्थज्ञानकामो अधिकारी न कल्पनीयः। विश्वजितादि अनुष्ठानार्थम् एव अधिकारी कल्पनात्। विश्वजिता यजेत् इत्यादि अनुष्ठानार्थम् एव अधिकारी कल्प्यते। विधीनाम् अधिकारी पर्यवसायित्व नियमस्य अप्रामाणिकत्वात्। अन्यथा काम्यविधीनां फलपर्यन्तत्वदर्शनमात्रेण निषेधनैमित्तिकविध्योरपि तत्कल्पना प्रसंगात्। यदि विधि नियम अधिकारी पर्यवसायित्व नियमस्य प्रामाणिकत्वं स्यात् चेत् काम्यविधीनां फलपर्यन्तत्वदर्शनमात्रेण निषेधनैमित्तिकविध्योरपि निषेध नैमित्तिक विध्यो निषेध विधि विध्योरपि तत्कल्पना प्रसंगात्। येषु अपि अप्रामाणिकत्वं स्यात् अधिकारी कल्पनात्।
एवं च अध्ययनविधेरज्ञ अर्थज्ञानपर्यन्तत्वाभावेन विचाराभावे विदुषीभावपर्यन्तस्य आवहनन विधेर् आवृत्त्यभाव इति अनुपपत्त्यभाव अनुपपत्ति अभावाद् विचारोऽपि न विद्याक्षिप्तः स्यात्। यथा अध्ययनविधिः अर्थज्ञानपर्यन्तत्वाभावेन यदि अध्ययनविधिः एवं च अध्ययनविधिः यदि पर्यन्तत्वं तस्य न भवति, अर्थज्ञानपर्यन्तत्वम् अध्ययनविधिर्नास्ति, अतएव विचारः न भवति। तो एवं यथा विदुषीभावपर्यन्तस्य आवहनन विधे यजमानपत्रि किं आवहननं भवति व्रीह्यादीनां, तस्य विदुषीभावपर्यन्तस्य आवहनन विधेरावृत्त्यभावः। आवहननं कियदवधिकं करणीयं यावत् विदुषी भवति, तस्य तुष इति व्रीहि इत्यादीनां तुषादीनां पार्थक्यं भवति, तावत् आवहननं भवति। विधेर्वृत्त्यभावः इव अनुपपत्ति अभावात् विचारोऽपि न विद्याक्षिप्तः स्यात्। तत्र विचाराभावः, अत्र ज्ञानपर्यन्तत्वाभावात् विचाराभावः, विचारः अपि विद्याक्षिप्तः न स्यात्। केवलम् अध्ययनमात्रम्, अक्षरग्रहणमात्रम् एव तावत् विद्याक्षिप्तः अस्यैव विधिः भविष्यति। अध्ययनविधेः ज्ञानपर्यन्तम् ज्ञानपर्यन्तं नाम अर्थज्ञानपर्यन्तं विचारो विद्याक्षिप्तः न स्यात्। ननु अध्ययनादिविधि अनाक्षिप्तोऽपि विचारः तद्विधिभिः अनुष्ठेयार्थज्ञानम् अपेक्षमाणैराक्षिप्तः स्यादिति चेत् मय्वम्। तत्र वादिः प्रत्यवस्थितः अध्ययनविधि अध्ययनाक्षिप्तोऽपि विचारः क्रतुविधिभिरनुष्ठेयार्थज्ञानम् अपेक्षमाणैराक्षिप्तः स्यादिति। क्रतुविधिः भवति यज्ञः, ज्योतिष्ठोमेन यजेत् स्वर्गकामः इत्यादिवत् क्रतुविधिः तेन क्रतुविधिना कथं यजेत इति अनुष्ठेयस्य अर्थस्य ज्ञानं भवति। तद्वत् अध्ययनविधि अनाक्षिप्तोऽपि विचारः तत्र भङ्ग्या भवत्येव। तो स्यादिति चेत् मय्वम् निवार्यते। एवं मय्वम् तत्कृतुविधयो हि तत्कृत्वानुष्ठानकाले व्रीहि यव पश्वादिकम् इव अनुष्ठेय अर्थज्ञानमपि तत्तत्कृतमात्रोपयुक्तम् अपेक्षन्ते। स्वाध्यायग्रहणानन्तरम् एव कृत्स्नस्वाध्यायार्थज्ञानम् अपेक्षन्ते। तत्तत्कृतविधयो हि तत्तत्कृतानुष्ठानकाले व्रीहि यव पश्वादिकम् इव अनुष्ठेयार्थज्ञानमपि तत्तत्कृतमात्रोपयुक्तम् अपेक्षन्ते। एकः विद्वान् अत्र आगतः, स कर्मज्ञानयोः समुच्चयम् इच्छति। ज्ञानकर्मणोः समुच्चयः, तत् कर्मज्ञान तस्य प्रत्युत्तरं शिवार्गमणिकायां वर्तते। अध्ययनविधि तत्तत् क्रतुमात्रोपयुक्त तत्तत् क्रतु अनुष्ठानकाले यदानीं यज्ञादीनाम् अनुष्ठानं भवति, यद्वा साधारणे अग्निहोत्रादि पंचभूतसंस्कार परिस्तरण परिसमोहन इत्यादिभिः अग्न्याधानं यथा भवति तद्विषयकं ज्ञानं भवति। तत्र यादृशं ज्ञानम् अपेक्षते ब्रह्मज्ञानं तेन समुच्चयः अत्र नास्ति। व्रीहि यव पशु आज्यादिकमेव अनुष्ठेयार्थज्ञानम् अपि तत्तत्कृतमात्रोपयुक्तम् अपेक्षन्ते, न तु स्वाध्यायग्रहणानन्तरमेव। स्वाध्यायो ध्येतव्यः इत्यस्मिन् अनेन स्वाध्यायग्रहणानन्तरम् एव कृत्स्नस्वाध्यायार्थज्ञानं, तत्र तु कृत्स्नस्वाध्यायार्थज्ञानम् अपेक्षते। तो यद्भवता प्रोक्तम् अनुष्ठेयार्थज्ञानं ज्ञानवत् यहापि तत्र विचारः अध्ययनविधिः अनाक्षिप्तोऽपि विचारः कृतुवत् विधिभिरनुष्ठेयार्थज्ञानवत्
तत्र ज्ञानम् अपेक्षमाणैराक्षिप्तः स्यात् तन्न तत्तत् कृत्वानुष्ठानकाले तत्तत् मात्रोपयोगी अर्धज्ञानं तु उपदेष्टृवचनादितिभिः सम्भवति न नियमेन विचाराक्षेपः सिद्ध्येत पर्यन्तत्वाङ्गीकारेऽपि वेद व्याख्यानेन पित्रादिवचनेन वा न्यायविचारं विना अपि अस्य वाक्यस्य अयमर्थ इति न्यायसिद्धार्थकथनरूपेण स्वाध्यायार्थज्ञानं सिद्ध्यति इति नियमेन विचाराक्षेपो न सिद्ध्यति इति तुल्यम् इति चेत् न पित्रादिवचनेन वेदव्याख्यानेन न्यायविचारेण विचारं विनापि अस्य वाक्यस्य अयमर्थ इति न्यायसिद्धार्थ कथनरूपेण स्वाध्यायार्थज्ञानं सिद्ध्यति। ये पुनः वादी अत्र वादिना आशंक्यते यथा अस्मिन् वाक्ये किं व्रतेन दीक्षाम् आप्नोति दीक्षया आप्नोति दक्षिणाम् अत्र दक्षिणा इति पदेन द्रव्यादिकं नास्ति सुवर्णादिदक्षिणायाः प्रसङ्गः नास्ति यज्ञे यत् दाक्षिण्यं भवति यज्ञानुष्ठाने पाटवम् आयाति दक्षिणा इति पदेन तद् दक्षिणा इत्यस्य अर्थः नास्ति नियमं विनापि ईदृशं ज्ञानं भवितुमर्हति न्यायविचारं पित्रादिवचनं विनापि अस्य वाक्यस्य अयमर्थः इति न्यायसिद्धार्थकथनरूपेण स्वाध्यायार्थज्ञानं सिद्ध्यति इति नियमेन विचाराक्षेपो न सिद्ध्यति इति तुल्यम् इति चेत् न तुल्यं नाम यथा वेदादिज्ञानं वेदादिज्ञानवत् वेदस्य विधिविषयकम् अनुष्ठेयार्थज्ञानादिवत् तत्रापि अध्येतुः अर्थज्ञानं यद्वा विचारः तत्रापि सम्भवति इति नियमेन उभयोः समानता स्यात् इति चेत् न शब्दानाम् अनन्त्यात् व्याकरणं विना सिद्धरूप प्रदर्शनेन सकलसाधुशब्दज्ञानस्य एव वेदवाक्यानाम् अनन्त्येन न्यायविचारं विना प्रतिवाक्यमर्थप्रदर्शनेन सकलवेदार्थज्ञानस्य सम्पादयितुम् अशक्यत्वात् तो अत्र खण्डशः एकैकस्य प्रसङ्गस्य प्रकरणस्य वाक्यस्य वा ज्ञानं वरम् एवं स्यात् केषाञ्चित् प्रातिभम् अपि ज्ञानं भवति प्रातिभं भवति सहस्रशीर्घा इति अधीयतां यः सहस्रशीर्घा इति अस्य अध्ययने सहस्र इति पदस्य दशगुणितं शतम् इति अर्थः न भवति किन्तु अनन्त एव अर्थः भवति इति केषाञ्चित् भिन्नरीत्यापि अर्थज्ञानं सम्भवति तावत् अंशमात्रस्य एव अर्थज्ञानं भविष्यति अत्र तु कार्त्स्न्येन अपेक्षते सम्यक् सकलवेदार्थज्ञानस्य सम्पादयितुम् अशक्यत्वात् कथं व्याकरणं विना शब्दानाम् आनन्त्यात् शब्दानाम् आनन्त्यं क्वचिदस्याः परमं जगाम तत्र प्रोक्तं प्रतिपदपाठेन महाभाष्ये वर्तते बृहस्पति इन्द्राय वर्षशतं प्रतिपदरीत्या शब्दज्ञानं शिक्षितवान् तर्हि तदानीमपि तस्य पारं न जगाम साम्प्रतिका इदानीन्तन यदि मनुष्याः शतवर्षीयाः भवन्ति अधिकं जीवन्ति शतवर्षं जीवन्ति शब्दानाम् आनन्त्याद् व्याकरणं विना सिद्धरूपप्रदर्शनेन सकल साधुशब्दज्ञानस्य एव वेदवाक्यानाम् आनन्त्येन न्यायविचारम् अनन्तो वै वेदाः इत्यपि ब्राह्मणग्रन्थेषु वाक्यं प्राप्यते वेदानाम् आनन्त्यम् एव तावत् वेदवाक्यानाम् आनन्त्येन न्यायविचारं विना प्रतिवाक्यम् अर्थप्रदर्शनेन सकलवेदार्थज्ञानस्य सम्पादयितुम् अशक्यत्वात् तुल्यरूपेषु हि वाक्येषु न्यायसिद्धा
परस्पर भिन्नार्थ व्यवस्था तुल्य रूपेषु शब्देषु षत्वर्णत्व तदभावादि व्यवस्था षत्वर्णत्वादि वाचक षत्वर्णत्वादि व्यापकं विना एव न्याय विचारं विना मनः प्रत्ययं ग्रहीतुम् असंकरेण धारयितुं च शक्या। तथा हि कथमुद्भिदादि शब्द वैलक्षण्येन अर्थान्तरमूढत्वाविशेषेऽपि शेनाभिचरन् यजेत पंचदशा याज्यानि इत्यादिषु शेनाद्यादि शब्दानां कर्मणामत्वं दधना जुहूति पयसा जुहूति इत्यादिषु दध्यादि शब्दानां न कर्मनामत्वं शेनादि शब्दानां कर्मनामत्वं शेनेन अभिचरन् यजेत पंचदशा न्याज्यानि इत्यादिषु शेन आज्यादि शब्दानां कर्मनामत्वं कर्म येषां नाम कर्म नाम भवति दधना जुहोति पैसा जुहो इत्यादिषु दध्यादि शब्दानां न कर्मनामत्वं कथं च कर्मनामत्वेपि राजसूयेण स्वराज्य कामो यजेत अग्निहोत्रं जुहुयात् स्वर्गकाम इत्यादिषु राजसूयाग्निहोत्रादि शब्दानां सन्निहित सकल याग होम नामत्वं ज्योतिष्टोमेन स्वर्गकामो यजेत दर्शपूर्णाभ्यां दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यादि श्रुतिषु ज्योतिष्टोम दर्शपूर्णमासा शब्दानां सन्निहित यागेषु कतिपय यागनामत्वं कथंच मासाग्नि कतिपय नाम यावत् सन्निहित यागेषु येषु कतिपय याग नामत्वं सर्वेषां न भवति कतिपय नाम याग कथं च मासमग्निहोत्रं जुहोति वारुण्या निष्कासेन तुषैश्चावभृतं यन्ति इत्यादिषु अग्निहोत्रादि नामानि नामन्यत्र किंचित कर्मनामत्वेन कर्मनामत्वेन सिद्धानां शब्दनामनि यत्र किंचित कर्मनामत्वेन सिद्धानां कुण्डुपायिनां अयनवरुण प्रघासादि प्रकरणान्तर्गतानां कर्मान्तरनामत्वम् एतावता वाक्येषु न्यायसिद्ध परस्पर भिन्नार्थ व्यवस्था तुल्य रूपेषु शब्देषु ये तत्र सकल वेदार्थ ज्ञानस्य व्याकरण और न्याय विचारं विना संपादयितुम् अशक्यत्वात् इत्यस्य अत्र व्याख्यानं भवति। आज्यभागौ यजति यज्ञा ये वस्रुवेण आधारमाधारयति इत्यादिषु आधाराज्यभागादिशब्दानां अन्यत्र किंचित् कर्मनामत्वेन सिद्धानां गृहमेधीय उपसदादि प्रकरणान्तर्गत्वेपि प्रसिद्ध कर्म परामर्शित्वं कथं च कर्म बहुत्व श्रवण विशेषेऽपि द्वादशाहं वृद्धिकामा उपेयुः सत्रमासीरन् इत्यादिषु विहितानां सत्राणाम् अनेककर्तृकत्वं सत्राद् उदवसाय पृष्ठशमनीयेन सहस्रदक्षिणेन विहितस्य पृष्ठशमनीयस्य एककर्तृकस्य कथंच मंत्रार्थवादयोः पारार्थ्या अविशेषेऽपि मंत्रोक्तं फलमंगेषु अन्ये अन्वेति इति नार्थवादोक्तम् कथंच मंत्रोक्तत्वाविशेषेऽपि सूक्तवाकादि मंत्रोक्तम् आयुरादिफलं विवक्षितं न तु इडोपाह्वानादि मंत्रोक्तं यज्ञपतिवृद्ध्यादिकम् कथंच व्रीहीन् प्रोक्षति व्रीहीन् अवहन्ति इत्यादिषु विहितानां व्रीहिधर्माणां पुरोधाश साधनत्वाविशेषादि अवसाधारणं रथंतरं प्रस्तूयमाने सस्मीलयेत् इत्यादिषु विहितानां रथंतरधर्माणां पृष्ठस्तोत्र साधनत्वाविशेषेऽपि न बृहत् साधारण्यम् कथंच तान् पर्यग्नीकृतान् उत्सृजति ब्रह्म साज्ञा लभत इत्यत्र वाजपेयगत प्राजापत्य पशूनाम् ईशानाय परस्वत आलभते तान् पर्यग्नीकृतान् उत्सृजति इत्येव
तदन्ताङ्ग रीति विधानं न भवति, किन्तु अलम्भोत्कर्ष विधानार्थ प्राप्त तात्कालिक अलम्भोत्कर्ष विधानार्थ विधानार्थ प्राप्त तात्कालिक आशुक व्यापारोपर परमाणुवाद मात्रम उत्सृजति। पंचशारदीये तु चतुर्षु संवत्सरेषु सप्तदशानाम् उक्षणाम् उत्सृजति। तदन्ताङ्गिरीति विधानमेव तु न तु पंचम संवत्सर इदुवत्सराय संवत्सराय परिवत्सराय कृणुता बृहन्नमः इति वर्तते। तत्र पंच शारदीये चतुर्षु संवत्सरेषु सप्तदशानाम् उक्षणाम् उत्सृजति। तदन्ताङ्गिरीति विधानमेव न तु पंचम संवत्सरस्य संवत्सर कर्तव्यालम्भकोत लम्भोत्कर्षार्थ प्राप्तता कालिक तद्व्यापारोपरम इति। पंचरात्रिये चतुर्षु संवत्सरेषु सप्तदशानाम् उक्षणाम् उत्सृजति तदङ्गाङ्गिरीति विधानमेव पंचम संवत्सरे यद् कर्तव्यं तस्य व्यापारस्य उपरमा तत्र नास्ति। कथञ्च विज्ञानमानन्दं ब्रह्म इत्यादि श्रुतियुक्ताभेदः तात्विक स्वरूपाभेदः न तु सर्वं खलविदं ब्रह्म इत्यादि श्रुतियुक्त इत्यादि संदेह पार्व एतावता किम् अर्धज्ञानम् इदानीं विचारः। तात्विक स्वरूपाभेदः न तु सर्वं खलविदं ब्रह्म इत्यादि श्रुतियुक्त इत्यादि संदेह परंपराम् उत्तीर्य उपदेशमात्र लब्धम् एतादृशम् अर्थं कश्चित् दधीत। श्रद्धानो हि हृदि असंकरेण को धारयेत। कथञ्च अग्रे विज्ञानमानन्दं ब्रह्म इत्यादि श्रुतियुक्त अभेदः तस्य तात्विक स्वरूपं कथं च विज्ञानमानन्दं ब्रह्म इत्यादि श्रुतियुक्त अभेदः इत्येव समीचीनं। श्रुतियुक्त अभेदः श्रुतियुक्त अभेदः न तु सर्वं खलुदं ब्रह्म इत्यादि श्रुतियुक्त इत्यादि संदेह परंपराम् उत्तीर्य अभेदज्ञानं विज्ञानमानन्दं ब्रह्म इत्यस्मिन् अभेदज्ञानं प्रतिपादितं, किन्तु सर्वं खलुदं ब्रह्म इत्यत्र नै। तो यस्य ईदृशः संदेहः तस्य संदेह परंपराम् उत्तीर्य उपदेशमात्र लब्धम् एतादृशम् अर्थं कश्चित् आदधीत वा कः श्रद्धां कुर्यात्। एतादृशे ये संदेह केषाञ्चित् श्रुतीनाम् अभेदज्ञाने तात्पर्यम् अन्येषां नास्ति इत्यादि ये संदेह परंपरायाः पराम् उत्तीर्य येषां संदेहः नास्ति उपदेशमात्र लब्धम् एतादृशम् अर्थं कः श्रद्धधीत। श्रद्धानो वा हृदि असंकरेण को धारयेत। केवलं श्रद्धा यदि कश्चित् श्रद्धापि जन्येत श्रद्धापि उत्पद्येत श्रद्धानः अपि हृदि असंकरेण को धारयेत। अत्र असांकर्येण इति पदं स्यात्। हृदि अंसकरेण न हृदि संकरेण हृदि असंकरेण पुरापि भेदवाक्येषु नानाविधेषु वाक्येषु सत्सु पूर्वमेव अधीतेषु सत्सु तेभ्यः विलक्षणत्वेन हृदये श्रद्धानः अपि एवं कः धर्तुं शक्नोति। अपि च केषांचित् वाक्यानां तात्पर्य अविषयेवार्थः स्वारस्येन प्रतीयते। ये अवान्तरादि वाक्य व्यतिरिक्तानां तात्पर्य अविषयत्वं भवति, स्वारस्येन प्रतीयते। तात्पर्य विषयस्त्वर्थः उपदिष्टोऽपि न हृदयम् अधिरोहति।
केषाञ्चित् वाक्यानां तात्पर्य अविषयः एव अर्थः स्वारस्येन प्रतीयते। तो तत् विषयस्तु अर्थः उपदिष्टोऽपि न हृदयम् अधिरोहति। केषाञ्चित् येषां मुख्ये तात्पर्ये येषाम् अर्थः अविषयः स्वारस्येन प्रतीयते ते यदि उपदिष्टाः अपि ते हृदयं नाधिरोहति। तथा यथा यस्य हविर्निरुक्तं पुरस्तात् चन्द्रमा अभ्युदेति त्रेधा तण्डुलान् विभज्ये मध्यमाः स्युः तान् अग्नये दात्रे पुरोडाशम् अष्टकपालं कुर्यात् ये स्थविष्ठाः तान् इन्द्राय प्रदात्रे दधंश्चरुं ये अनिष्ठाः तान् विष्णवे शिपिविष्टाय श्रिते चरुम् इत्यत्र त्रेधा तण्डुलान् विभजेत् इति वाक्यस्य अविष्माणपुरोडाशचरु द्वयसौकर्याय दार्शिकाग्नेय दर्श पूर्णमा दर्शयागे आग्नेय यागार्थ तण्डुलानां मध्यमस्थ अविष्ट अनिष्ट भावेन त्रेधा विभागः। तत्र यागार्थं तण्डुलान् त्रेधा विभजेत। एक केषाञ्चित् कस्यचित् अनिष्ठान् शिपिविष्टाय और ये मध्यमाः दात्रे अग्नये दात्रे पुरोडाशम् अष्टकपालं कुर्यात् और ये तण्डुल मध्यमा स्युः अग्नये दात्रे पुरोडाशम् स्थविष्टः इंद्राय प्रदात्रे दधंश्चरु अनिष्ठाः तत्र शिपिविष्टाय तण्डुलान् विभजेत् इति वाक्यस्य करिष्यमाणपुरोडाशचरुद्वय सौकर्याय दार्शिकाग्नेय यागार्थ तण्डुलानां मध्यस्थभावेन त्रेधा विभागो अर्थ इति स्वारस्येन प्रतीयते। एवं मध्यमादिवाक्यानां स्वारस्येन नाम किमपि न्यायव्याकरणं विनापि केवलं निगदेनैव अस्य एवं विधा अर्थः स्फुरति। यः पशुकामः स्यात् सोमावास्याम् इष्ट्वा वत्सपानपा कुर्यात् ये मध्यमाः स्युस्तान् अग्नये दात्रे पुरोडाशम् अष्टाकपालं कुर्यात् ये स्थविष्ठास्तान् इन्द्राय प्रदात्रे दधं चरुं ये निष्ठास्तान् विष्णवे शिपिविष्टाय श्रिते चरुमिति काम्येष्टि विशेष विधानान्तर्गतवाक्यानाम् इव तत्तद्देवता विशेष विशिष्ट याग विधिरर्थः प्रतीयते। अत्र तु स्वरसतः एवं अर्थः लगति स्वारस्येन अर्थः प्रतीयते। द्वितीये उदाहरणे त्रेधा तण्डुलान् इति वाक्यस्य दार्शिक हविषा सर्वेषाम् अग्न्यादिभ्यः पूर्वदेवताभ्यो अपनयो अर्थः। तत्तद् द्रव्यदेवता विशेष विशिष्ट याग विधिरर्थः प्रतीयते। अपनीत पूर्व देवतानां तण्डुलदधिश्रित रूपाणां दार्शिक हविषां देवान्तर संयोजनेन प्रक्रान्तस्य दर्शस्येव कालापराधीन निमित्त प्रयोगान्तरविधिरर्थः न तु तन्निमित्त कर्मान्तर विधिरर्थः इति न्याय सिद्धार्थस्तु शतवारमुपदिष्टोऽपि न्यायोपन्यासं विना न हृदयमधिरोहति। दर्श काल अपराधीन निमित्त प्रयोगान्तर विधि अर्थः अत्र वर्तते न तु तन्निमित्त कर्मान्तर विधि अर्थः। तो अस्य न्याय सिद्धार्थः अस्तु शतवारमुपदिष्टोऽपि न्यायोपन्यासं विना हृदयं नाधिरोहति। स्पष्टं जातं न वा? अपनीत पूर्वदेवतानां तण्डुलदधिश्रित रूपाणां दार्शिक हविषां देवतान्तर संयोजनेन प्रक्रान्तस्य दर्शस्यैव कालापराधिनिमित्तक प्रयोगान्तर विधिः काल अपराध
मया एव शुद्धं पठितं। कालापराध निमित्तक प्रयोगान्तर विधिरर्थः। कालापराधः, ये कालापराधः भविष्यति, कालापराधः तस्य प्रायश्चित्तं यद् प्रायश्चित्तरूपं दर्शस्यैव कालापराध निमित्तिक प्रयोगान्तर विधि अर्थः न तु तन्निमित्त कर्मान्तर विधिरर्थः इति न्यायसिद्धार्थस्तु शतवारमुपदिष्टोऽपि न्यायोपन्यासं विना न हृदयम् अधिरोहति। ये केवलं न्यायेनैव सिद्ध्यते, केवल स्वरसतः। पुरा प्रोक्तं स्वरसतोऽपि यस्वारस्येन यस् अर्थः प्रतीयते, ये विभाग इति अर्थः स्वारस्येन प्रतीयते, तद्वद् अत्र न प्रतीयते स्वारस्येन। अत्र न्यायोपन्यासं विना अर्थः हृदयं नाधिरोहति। अपरः दृष्टान्तः दीयते, यथा त्वाष्ट्रं पात्नीवतम् आलभेत इति प्रकृत्या। त्वाष्ट्रं पात्नीवतम् आलभेत इति प्रकृत्या पर्यग्निकृतं पात्नीवतम् उत्सृजत्य आज्येन शेषं संस्थापयति इति श्रवणस्य पशोः पर्यग्निकरणान्तम् अंगकलापं कृत्वा पशुं विसृज्य पशुद्रव्यकतया उपक्रान्तस्य यागस्य आज्येन समापनं कर्तव्यम् इत्यर्थः स्वारस्येन प्रतीयते। प्रयोगादिषु अर्थेपि तिपर्यज्ञ कृत्वा उदगुद्वास्य इत्यादि सर्वं वर्तते। आज्यस्य तत्र आज्यशुद्धिः पशुं विसृज्य पशुद्रव्यकतया उपक्रान्तस्य यागस्य आज्येन समापनं कर्तव्यम्। तो ये स्वारस्येन अस्य अर्थः एवं प्रतीत। अत्र न्यायोपन्यासं नापेक्षते। अमुमेव अर्थम् अवलम्ब्य कल्पसूत्रप्रवृत्तिरपि दृश्यते। पर्यग्निकृतम् उत्सृज्याज्येन शेषं संस्थापयति यावन्ति पशोरवदानानि स्युः तावन्त्या आज्यस्य अवद्येत पशुधर्माज्यं भवति इति। अवद्येत इति अवदान खंडे वस्तुतस्तु कल्पसूत्रकार गृहीतोपि नायमस्य वाक्यस्य अर्थः। तो ये कल्पसूत्रः कारः अपि अत्र प्रत्याक्षिप्तः। कल्पसूत्रकारेण यद्यपि ईदृशः अर्थः गृहीतः तथापि अस्य वाक्यस्य एवं विधो अर्थः न भवति। तस्य पर्यग्निकृतमुत्सृज्याज्येन शेषं संस्थापयति। उत्सृज्य पर्यग्निकृत पशुं विसृज्य उत्सृज्य आज्येन शेषं संस्थापयति यावन्ति पशोरवदानानि स्युः तावन्ति आज्यस्य अवद्येत पशुधर्माज्यं भवति इति। अस्य अवदानखण्डे वर्तते। अथ हृदयम् अथ ये अवदानखण्डे तन्न करणीयं केवलम् आज्येन आज्यस्य अवद्येत। आज्यस्य एव तत्र किं भवति, आज्यस्य अवद्येत पशुधर्माज्यं भवति। तत् पशुधर्माज्यम् इति आज्यम् एव पशुधर्मो भवति इति मन्ये अस्य अर्थः भविष्यति। तो कल्पसूत्रकारेण यादृशो अर्थः गृहीतः अयम् अस्य वाक्यस्य तादृश अर्थः नास्ति। यदि हि पर्यग्निकृतं पत्नीवतम् उत्सृजति इत्यनेन पर्यग्निकरणानन्तरं पशुर्देवतोद्देशेन त्यागो विधीयते, तदा मुख्येन पशुनेव यागस्य निवृत्तत्वात् न प्रतिनिधिना आज्येन शेषं समापनापेक्षा। यदि तु तेन पर्यग्निकरणानन्तरं पशोस्तूष्णीमेव विसर्जनं विधीयते तदा पशुर्देवता संबंधो न कृत इति अष्ट्रं पात्नीवतम् आलभेत इति अत्र आश्रुतस्य यागस्य अनुमापकं द्रव्यदेवता संबंध रूपं लिंगं प्रामाणिकम् इति याग एव तेनानुमितः स्यात्। कस्य शेष समापनापेक्षा? याज्येन शेषं समापयेत् तत्तु अत्र न कस्यापि इत्यर्थः।
तस्मात् पर्यग्निकृतवाक्यस्य पर्यग्निकरणान्तराङ्गरीत्या पशुयागस्य समापनम् अर्थः। आज्येन शेषं संस्थापयति, पूरा समापयति इति वाक्यस्य अवध्येत, आज्यस्य अवध्येत। शेषं संस्थापयति, न समापयति, नहीं संस्थापयति। संस्थापयति, संस्थापयति, संस्थापयति। आज्येन शेषं संस्थापयति इति वाक्यस्य आज्य द्रव्यकयागान्तर विधिरर्थः। यागान्तर विधि पूर्ववाक्यस्थित पात्नीवतस्य पात्नीवतपदानुवृत्त्या तस्य तृतीया विभक्ति परिग्रहेण एव देवता लाभः। पत्नीवत दैवत्यं पशुं प्रक्षेपेण विना सृज्य दैवत्य आज्ययागस्तदनन्तरमेव प्रक्षेपपर्यन्तं क्रियमाणः प्रक्रान्तस्य पशुयागस्य शेषसमापनमेव भवति इति शेषसंस्था शब्दौ गौणः। शेषं संस्थापयेत् इति गौणः शब्दः। एवं अयम् अस्य न्यायसिद्धो अर्थः सुभृत्वं कुपिता इत्यस्य इति अपास्तम् अशनं त्यक्त्वा कथायूषितां भूतादेव विवर्जिताः सुरभयः सृगन्धधूपादयः कोपं रागिणीमुञ्च मध्यवनतु दृष्टे प्रसीदाधुना सत्यं त्वद्विराहात् भवन्ति दयिते सर्वापमान्धादिशः। श्लोकस्य अत्र माधुर्यं यत् प्रोक्तं पुरा त्रिकण्ठभाष्ये माधुर्यं यत् प्रोक्तं भाष्ये ब्रह्मसूत्रस्य मधुरो भाष्य संदर्भो महार्थो नाति विस्तर। अस्य माधुर्यम् अपि भाष्य संदर्भः वर्तते। ये केवलम् अस्मिन् शिवार्कमणिदीपिकाकारेण लिखितं, मूले भाष्ये नास्ति। यस्य अर्थः बहुधा सुष्ठु ज्ञायते। सुभृत्वं कुपिते कुपिता इत्यपास्तमशनं त्यक्त्वा कथायोषितां दूरादेव विवर्जिता स्वरभयः सद्गन्धधूपादयः कोपं रागुणिमुच्य मन्यते दृष्टे प्रसीदाधुना सत्यं त्वद्विहरात् भवन्ति दयिते सर्वाममान्दादिशः। नायकस्य दिशा एव अन्धा भवन्ति, अतः स नायिका अवनते दृष्टे प्रसीदाधुना सत्यं तद् श्लोकस्य सुभृदयिता पद प्रसिद्धोपप्रसाद विरह पद मुख्यार्धलाभ स्वारस्य कामीकृत कामिनी प्रसादन व्यापारार्थतया प्रतीयमानस्य नयन रोगार्थकृत नयनोद्देश्य देश्यक आक्रोशार्थो वक्तृविवक्षादिगमनं विना एव न्यायानुसंधानं विना न हृदयमधिरोहति। यहापि ये लौकिकेपि साधारणेपि वाक्ये काव्यादौ न्यायानुसंधानं विना अर्थः हृदयं नाधिरोहति। वैदिके तु कावार्थः परब्रह्म वेदांत भागार्थस्तु नानाविधार्थ प्रतीतेः तदनुसारी वादी विप्रतिपत्ति बाहुल्यात् च न्याय विचारं विना कथम हृदयं नाधिरोहति एव। एवं अध्ययन विधेः स्वविषयानुष्ठापकत्वेन अर्थज्ञानपर्यन्तत्वाङ्गीकारे तस्य विचाराक्षेपकत्वं सिद्ध्यतीति न तदसिद्ध्यशङ्कावकाशः। एवं अध्ययन विधेः स्वविषय अनुष्ठापकत्वेन
पर्यन्तत्वाङ्गीकारे तस्य विचाराक्षेपकत्वं सिद्ध्यति न तदसिद्धिशङ्कावकाशः विचारसिद्धिशङ्कावकाशः नास्ति। ननु अध्ययनस्य अध्यापनविधिः प्रयुक्तत्व अंगीकारे तत्रार्थ ज्ञान कामस्य अधिकारिणो कल्पनीयत्वेन अध्ययनानन्तरं स्वाध्यायार्थज्ञानं न्यायविचारप्राप्तौ अपि कृत्वानुष्ठानप्रकाराणाम् उपदेष्टृवचनादिभिर् अवगमसम्भवी मंत्रवत् स्वनुष्ठेयेषु मंत्रै एव अनुष्ठेयार्थज्ञानस्य अपेक्षितत्वात् तदर्थं मंत्राणाम् अर्थज्ञानाय विचारापेक्षा स्यात्। ये वादिना अत्र वादिना आशंक्यते, अत्र वादी आशंकति अध्ययनस्य अध्यापनविधिप्रयुक्तत्व अंगीकारे यदि अध्ययनस्य अध्यापनविधि प्रयुक्तत्वम् अंगीक्रियते चेत् तत्र अर्थज्ञानकामस्य अधिकारिणोऽपि अध्ययने अधिकारिणः अपि अर्थज्ञानकामः कामत्वे सति कल्पनीयत्वेन अधिकारिणो अकल्पनीयत्वेन अध्ययनानन्तरम् एव कृष्णस्वाध्यायार्थज्ञानं न्यायविचारप्राप्तौ अपि कृष्णस्वाध्यायार्थज्ञानार्थम् अध्ययनानन्तरम् एव कृष्णस्वाध्यायार्थज्ञानं तत्र क्रमः पूर्वमेव प्रोक्तम् अक्षरग्रहणं उच्चारण प्रत्युच्चारणरीत्या अक्षरग्रहणं भवति, तदनन्तरं भवति अर्थज्ञानं, तदनन्तरं भवति विचारः। तो एवम् अंगीकारे तत्र अर्थज्ञानकामस्य अधिकारिणो अर्थज्ञानार्थं न्यायविचारप्राप्तौ अपि कृत्वानुष्ठानप्रकाराणाम् उपदेष्टवचनादिभिरवगम संभवेपि कृतानुष्ठानप्रकाराणाम् उपदेष्टवचनादिभिरवगम संभवेपि कृतानुष्ठानप्रकाराणाम् उपदेशः वाक्यैरेव न भवति, उपदेष्टवचनादिभिरवगम संभवेपि। तत्र दृष्टानुकारितया कस्य किं करणीयं कस्य को अर्थः इति संसर्गेणैव भवति, आसत्यापि भवति याज्ञिकानां। तो पुस्तके ग्रन्थेभ्यः एव अर्थज्ञानं स्यात् इति नियमः नास्ति, वयान्तरेण अपि भवितुं शक्नोति। उपदेष्टॄणां वचोभिरपि तेषां क्रतु अनुष्ठानप्रकाराणां ज्ञानं भवति, अर्थज्ञानं भवति। मंत्रवत् स्वनुष्ठेयेषु मंत्रैरेव अनुष्ठेयार्थज्ञानस्य अपेक्षितत्वात् अनुष्ठेयानामपि यथा मंत्राणां ज्ञानम् अपि भवति उपदेशवचनादिभिः, तद्वत् मंत्रैरेव अनुष्ठेयार्थज्ञानस्य अपेक्षितत्वात् तदर्थं मंत्राणाम् अर्थज्ञानाय विचारापेक्षा स्यात्। अर्थानां मंत्राणां विचारं विनार्थनिर्णयासंभवादिति इति चेत् उच्यते। न्यायेन निर्णयार्थानां न्यायेनैव निर्णीयते, अर्थात् यत् येषाम् अर्थः स्वारस्येन न प्रतीयते तादृशानां मंत्राणां विचारं विना अर्थनिर्णयः न संभवति इति चेत् उच्यते। मान्त्रवर्णिक द्रव्यदेवता फलाद्यूह अनूह निर्णयादिभिरनुष्ठान प्रकारावगत्यर्थं मंत्रार्थ निर्णायक न्याय विचारापेक्षायाम् अपि मंत्रैरनुष्ठेयार्थ स्मरण सिद्ध्यर्थं न तदपेक्षास्ति। कस्य अपेक्षा? न्यायस्य विचारम् अपेक्षा नास्ति। मंत्रवर्णिक निरुक्त व्याकरणादिभिः यथाश्रुत मंत्रार्थावगमे सति तत्रानुष्ठेय प्रकाशकं पदमस्ति, तत्र तेन तत्स्मरणं कार्यम् अर्थज्ञान विना अपि कर्तुं शक्यते। तद्विशेषणानां दर्भैः
त्रीणीत हरितै इत्यादौ समवेतार्थत्वे तद्विशिष्टस्मरणं दृष्टार्थम् अग्नि अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम इत्यादौ इव इत्यादौ इव असमवेत अर्थत्वे तद्विशिष्ट स्मरणम् अदृष्टार्थम् अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम इत्यादौ असमवेत अर्थ ये अस्मिन् अर्थः अस्मिन् वाक्ये न समवेतम् अन्यत्रस्मात् अर्थः आने ऊहनीयम् तद्विशिष्ट स्मरणम् अदृष्टार्थम् तत्र अनुष्ठेयार्थवाचकं पदं नास्ति तत्र श्रुतपदस्यैव वृत्त्यन्तरं कल्पनीयम् अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम इत्यादिषु श्रुतपदस्यैव वृत्त्यन्तरं कल्पनीयतु यत्र अनुष्ठेयार्थवाचकं किमपि पदं नास्ति अनुष्ठार्थं तु वर्तते आददे इति सम्पूर्णं मन्त्रं स्मर्यते भवतः पूष्णो हस्ताभ्याम् अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम आददे इति अधिकं वर्तते आददे तो आददे आदानम् अनुष्ठानम् एव तावत् तत्र केवलं पदं नास्ति तत्र श्रुतपदस्यैव वृत्त्यन्तरं कल्पनीयं यथा ऐन्द्रियागारः पत्यमुपतिष्ठत इति गार्हपत्यस्य उपस्थाने गार्हपत्योपस्थाने विनियुक्ते निवेशन संगमनो वसूनाम् इति मन्त्रे श्रुतस्य इन्द्रपदस्य गार्हपत्ये तत्र अनुष्ठेयार्थे वृत्त्यन्तरस्यापि योग्यं पदं नास्ति तद्वाचकस्य तत्र तद्वाचकस्य पदस्य अध्याहारः यत्र अनुष्ठेयार्थे वृत्त्यन्तरं न भवति यथा अश्विनोर्बाहुभ्यां पूष्णोर्हस्ताभ्याम् इत्यस्य मन्ये अत्र पूष्णो हस्ताभ्याम् इति द्वित्राः मन्त्राः सन्ति वृत्त्यम् अन्यत्रस्मात् तत्र अध्याह्रियते वाचकस्य पदस्य अध्याहार यथा इखेत्वोति मन्त्रे छिनद्मि इति पदस्य इति आदि उपदेष्ट्रवचने नैव मन्त्रैर् अनुष्ठेय अर्थस्मरणात् सिद्धेः इखेत्वेति शाखां छिनत्ति शाखां छिन्दति किं वर्तते इषेत्वा इति पदस्य इत्यादि उपदेष्ट्रवचनेनैव इखेत्वेति मन्त्रे छिनद्मि इति पदस्य आदि इत्यादि उपदेष्ट्रवचनेनैव मन्त्रैर् अनुष्ठेयार्थस्मरण इखेत्वा इति शाखां छिनन्ति इखेत्वा इति मन्त्रेण शाखा छिद्यते तत्र मन्त्रे तु किं करणीयम् इति न लिखितम् उपदेष्ट्रवचनेनैव अनुष्ठेयार्थस्मरणं भवति इखेत्वा उपदेष्ट यथा भाष्ये उपटमहिधरे यद्वा सायणे इखेत्वा इत्यनेन शाखाहरणम् इति मन्त्रं वर्तते आहरणं शाखाम् आहृत्य तत्र छेदनार्थं भवति मन्त्रे छिनद्मि इति पदस्य इति उपदेष्ट्रवचनेनैव मन्त्रैः अनुष्ठेयार्थस्मरणसिद्धेः तत्र अनाश्वासनीयस्य विचारनिवर्धनीयस्य निवर्धनीयशङ्कास्पदस्य कस्यचित् अर्थस्य अभावात् तत्र विचारेण कश्चित् अत्र शङ्का एव नास्ति उपदेष्ट्रवचनेनैव छिनद्मि इति पदस्य अध्याहारः भवति तत्र विचारात् पूर्ववृत्तत्वं न उपपद्यते तत्र न किमपि न्याय यद्वा व्याकरणादि दृष्ट्या अत्र विचारः यत्किञ्चित् करः अर्थात् यथा मन्त्रस्य अर्थः स्वरसतः प्रतीयते एवम् अस्य अनुष्ठेयार्थः अपि
उपदेष्टपदेन उपदेष्टवचनेनैव प्रतीयते। तत्र विचारात् पूर्वतत्त्वं नोपपद्यत इति तदुपपत्त्यर्थं तस्य स्वविधि प्रयुक्तत्वसमर्थनं युक्तमेव। अत्र वादी अत्र शंका क्रियते कार्यलिंगानुमानेन अपि अवगन्तुं शक्यस्य ब्रह्मणो वेदैकगम्यत्वाभावात् तद्विचारे वेदाध्ययनं नियमेन पूर्ववृत्तं वक्तुं युक्तम् इत्याशंक्याः धर्मवत् इति। धर्मवत् ब्रह्मणोऽपि वेदैकसिद्धत्वात् अनधीतवेदस्य धर्मवत् ब्रह्मणोऽपि वैदिक अत्र एनं किं भवति अस्य पूर्वपक्षम् आदौ पूर्वपक्षः उपस्थाप्यते। कार्यलिंगानुमानेन अपि अवगन्तुं शक्यस्य ब्रह्मणः वैदैकगम्यत्वाभावात् तद्विचारे वेदाध्ययनं नियमे पूर्ववृत्तं वक्तुम् अयुक्तम्। शंका यदि क्रियते चेत् तस्य प्रत्युत्तरम् आह धर्मवत् ब्रह्मणोऽपि यथा धर्मः विधेयकसिद्धत्वात् तत्र अनधीतवेदस्य तद्विचारा अनुपपत्तेः। यथा स्वाध्यायानन्तर्यं तु सामान्यं साक्षात् ब्रह्मजिज्ञासाया अनन्तरं धर्मजिज्ञासाया अनन्तरं ब्रह्मजिज्ञासां कुर्यात् यद्वा धर्मजिज्ञासां विना एव ब्रह्मजिज्ञासां कुर्यात् स्वाध्यायानन्तर्यं तु यावत् सामान्यम्। ननु कार्यलिंग अचय जातं धर्मवदिति कार्यलिंगेन कर्तृमात्र सिद्ध संभवेपि विवक्षित अनंत मांगल्य गुणशालिनो नीलकंठत्वादि युक्त विग्रह विशिष्टस्य ब्रह्मणः सिद्धिः ततो न संभवति। वेदैकगम्यत्वेन गम्यमेव तथा भूतं ब्रह्म यथा प्राणिनां भोगवैचित्र्येण विचित्र कारणानुमान संभवेपि यागदानादि रूपो धर्मो वेदैकगम्यः। तो विवक्षित अग्रे वक्ष्यति भगवतः मांगल्यादि मांगल्यनाम शिवः नाम भवति एव मांगल्यम्। शिवः अनंत मांगल्य गुणशालिनो नीलकंठत्वादि युक्त विग्रह विशिष्टस्य नीलकंठत्वादि सकलमाशः कंठे तव न कुरुते न श्रियमहो अर्थात कुरुते एव। नीलकंठत्वादि युक्त विग्रह विशिष्टस्य ब्रह्मणः सिद्धि ततो न संभवति इति वेदैकगम्यमेव तथा भूतं ब्रह्म। तद्वत् प्राणिनां भोगवैचित्र्येण विचित्राकारणानुमान संभवेपि यागदानादि रूपो धर्मो वैदैकगम्यः इत्याशयः। तो अनधीत वेदस्य धर्म ब्रह्मणः धर्मस्य च ज्ञाने अनधिकारः तत्र सामर्थ्याभावात्। ननु ब्रह्मवत् वेदैकगम्यत्वम् इति वदता धर्मस्यापि वेदैकगम्यत्वम् अभ्युपगतम् इति धर्म ब्रह्म विचार साधारण कारणं वेदाध्ययनं न ब्रह्म विचारे नियमेन पूर्ववृत्तं भवेत् इत्याशंक्याः अनधीतवेदस्य अयम् अत्र आशयः बहुकाल साध्य अध्ययन काले निर्विचिकित्सं संध्यावन्दनादि अनुष्ठान सिद्धये प्रागेव अध्ययनात् धर्म विचारः कर्तव्यः। इति मारी और आशंका अतः आशंका भी वर्तते। आशयः न अनधीतवेदस्य तद्विचारः अनुपपत्तिः। तस्य कोऽर्थः बहुकालसाध्याध्ययनकाले। बहुकालसाध्यं नाम यदि चतुर्कृत्स्न वेदस्य अध्ययनं क्रियते 48 वर्षपर्यन्तं गुरुकुलवासादि नियमोपेतः चतुर्णां वेदानां स्वाध्यायः भवति। प्रतिवेद उपनयन रीत्या प्रतिवेद उपनयनं प्रतिवेद समावर्तनं षडङ्गानाम् अध्ययनं पश्चात् भवति। 12 वर्षपर्यन्तं तु न्यूनतमं। बहुकालसाध्याध्ययनकाले निर्विचिकित्सं संध्यावन्दनादि अनुष्ठानसिद्धये। संध्यावन्दनादि अनुष्ठान अत्र नैमित्तिकेषु संध्यावन्दनम् अत्र नैमित्तिकम् एव नित्यं श्रौत नित्य प्राप्त कर्म।
ये कात्यायन सूत्रे तु संध्यावन्दनं भवति कश्चित् यज्ञाङ्गविशेषः। संध्यावन्दनं नाम कश्चित् यज्ञस्य अङ्गभूतम् इति कृत्यं भवति। किन्तु अस्मिन् येषाम् अनुष्ठानसिद्धये प्रागेव अध्ययनात् धर्मविचारः कर्तव्यः। तो संध्यावन्दनं तो यतीनां बटूनाम् अधीयतां कृते अपि संध्यावन्दनं अनिवार्यं न वा? बटूनां कृते संध्यावन्दनम् अनिवार्यम्। केषाञ्चित् मते श्रौतत्वात् संध्यावन्दनादि ये स्वामिवर्या आसन् ते अतीव पण्डिताः, तेषां मते बटूनां कृते संध्यावन्दनम् अनिवार्यं नानिवार्यम्। आपोषान् इत्यादिवत् भिक्षाटनं स्नान शौचादिवत् संध्यावन्दनस्य श्रौत कर्मत्वात् श्रौते बटूनाम् अनधिकारित्वात् संध्यादौ तेषाम् अनधिकार एव। किन्तु अत्र दक्षिणानन्तरं संध्यावन्दनं अवश्यमेव करणीयम्। उपासीत् तत् अनुष्ठानादिसिद्धये प्रागेव अध्ययनात् धर्मविचारः कर्तव्यः। तो यावत् तस्य वेदाक्षरग्रहणं भविष्यति, अर्थज्ञानं भविष्यति, तात्पर्यज्ञानं भविष्यति, विचारः ब्रह्मविचारे तस्य योग्यता उत्पत्स्यति, तावत् किं संध्यावन्दन अग्निहोत्रादि ज्ञानं तस्य न स्यात्। तो प्रागेव अध्ययनात् धर्मविचारः कर्तव्यः। अत्र ये किम् अपवादः वर्तते। अवश्यं हि अध्ययनफलस्य अर्थज्ञानस्य सिद्धये अध्ययनात् प्राग ऊर्ध्वं वा धर्मविचारः कर्तव्यः। अर्थज्ञानं च अनुष्ठान औपायिकतयैव पुरुषार्थः न स्वतः। अर्थज्ञानं पुरुषार्थः स्वयं नास्ति ये मन्ये पूर्वपक्षः। न तावत् सिद्धान्ती वा सिद्धान्ते अर्थज्ञानं च अनधीतवेदस्य तद्विचारानुपपत्ति धर्मविचारानुपपत्ति। अत्र अयम् आशयः अनधीतवेदस्य तद्विचारानुपपत्तेः। अग्रे सूत्रेषु भवति संस्कारपरामर्शात् तदभावाभिलापात् च। तेनैव अच्छा न स्वतः अनुष्ठानस्य औपायिकतया एव पुरुषार्थः अर्थज्ञानस्य। अर्थज्ञानम् अनुष्ठान औपायिकतयैव पुरुषार्थः, स्वतः अर्थज्ञानम् पुरुषार्थः नास्ति। तच्चेत् अनुष्ठानमध्ययनकाले अपि अस्ति। तस्तदुपयोग्य अर्थज्ञानं ततः प्रागेव विचारो न क्रियेत। तच्चेत् अनुष्ठानम् अध्ययनकाले अपि अस्ति। अनुष्ठानं तच्चेत् ये अर्थज्ञानं तच्चेत् अनुष्ठानम् अध्ययनकालेपि अस्ति। अध्ययनकालेपि संध्यावन्दनादौ अनुष्ठानं भवति अस्ति। कुतस्तदुपयोगी अर्थज्ञानं ततः प्रागेव विचारो न क्रियेत। तस्य उपयोगी अर्थज्ञानम् अपेक्षते। यद् भवता प्रोक्तम् अध्ययनात् अनधीतवेदस्य तद्विचारानुपपत्तेः। तो अधीयतां येषाम् अध्ययनं सम्पूर्णं नाभूत् तेभ्यः संध्यावन्दन इत्यादि अग्निहोत्रादि कर्मसु अर्थज्ञानं भवत्येव। तो न स्यात् इति नियमः। तेनैव तदर्थज्ञानं भावनीयम् इत्यस्ति नियमः भवति, न स्वतः। यद्यपि अध्ययनेनैव वेदाक्षरराशिर्ग्राह्यः, यद्यपि अध्ययनेनैव वेदाक्षरराशिर्ग्राह्यः, तेनैव तदर्थज्ञानं भावनीयम् इति अस्ति नियमः। वेदाध्ययनं हि नाम अक्षरराशिग्रहणम्। अक्षरे गृहीतानामेव अक्षराणां तु अर्थः क्रियते। तेनैव वेदाक्षरराशिग्रहणेनैव अर्थज्ञानं भावनीयम् इति अस्ति नियमः। तथापि संध्यावन्दनादि अपेक्षित मंत्रग्रहणमेव तदनुष्ठानोपयुक्त विचारसाध्यम् अर्थज्ञानं विचारापेक्षित विषयवाक्यग्रहणं च विनाप्यध्ययनं भविष्यति।
संध्यावन्दनादि अवेक्षितमन्त्रग्रहणमिव तर्हि माणकाः यावत् सम्यक् वेदार्थं नाधिगच्छन्ति तावत् सवनः ऋतञ्च सत्यञ्च चापि युद्धः तपसोऽत्यजायत ततो रात्रिर्जायतस्ततः तदा समुद्रो अर्णवः समुद्रादर्णवः सवि संवत्सरो अजायत अहोरात्राणि विश्वस्य विशतो वशी सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत्। अर्थादि ऊहा न भवति, एष केवलम् अक्षरग्रहणमात्रं भवति। तदा वेदाध्ययनसमकालिकम् एव सन्ध्यावन्दनादिमन्त्राणाम् अक्षरग्रहणं पूर्वमेव कारयन्ति आचार्याः। तत्र अक्षरज्ञानं माभिभूत् अर्थज्ञानं भवति। अर्थज्ञानं विनापि संध्यावन्दनादौ अनुष्ठेयानां वाक्यानाम् अर्थज्ञानं माभिभूत् अक्षरग्रहणमात्रेणैव तत्र कार्यं सिद्ध्यति। बहवः वेदाध्ययनः अर्थज्ञानं नास्ति। अर्थज्ञानं स्यात् चेत् अत्र ऋचा वर्तते। सर्वेपि उत्तरार्धिनः अपि शुक्लयजुर्वेदीयाः तेपि अनेन मन्त्रेण अगमर्षणमन्त्रेण अगमर्षणं विनियुञ्जन्ति सन्ध्यादौ स्नानादौ। अगमर्षणमेव भवति ऋतञ्च सत्यञ्च इति अगमर्षणं। तस्य अक्षरग्रहणं भवति, केवलम् अक्षरार्थज्ञानं न भवति। तथापि यः सन्ध्यादौ विनियुज्यते अतएव भविष्यति नाम कुर्वन्तु नाम तस्य मुख्यः पक्षः अत्र न स्वीकृतः। ओम विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। प्रणमामि नारायण। अद्य श्रीराम